पुष्कराष्टकम्। श्रियायुतं त्रिदेहतापपापराशिनाशकं मुनीन्द्रसिद्धसाध्यदेवदानवैरभिष्टुतं तटेऽस्ति यज्ञपर्वतस्य मुक्तिदं सुखाकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। सदार्धमाससप्तपञ्चवासरे नरागतं तदन्यथान्तरिक्षगं सुतन्त्रभावनासुगं तदम्बुपानमज्जनं दृशां सदामृताकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। त्रिपुष्कर त्रिपुष्कर त्रिपुष्करेति संस्मरेत् सदूरदेशगोपि यस्तदङ्गपापनाशनं प्रपन्नदुःखभञ्जनं सुरञ्जनं सुधाकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। मृकण्डुकण्वमङ्कणः पुलस्त्य कण्वपर्वता अगस्त्य भार्गवौ दधीचि नारदौ शुकादयः सपद्मतीर्थपावनैकदृष्टयोदयाकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। सदा पितामहेक्षितं वराहविष्णुनेक्षितं तथा मरेश्वरेक्षितं सुरासुरैः समीक्षितम् इहैव भुक्तिमुक्तिदं प्रजाकरं घनाकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। त्रिदण्डिदण्डि ब्रह्मचारि तापसैः सुसेवितं पुरार्धचन्द्रमास्तथैव नन्दिकेश्वरादयः सवैद्यनाथनीलकण्ठसेवितं सुधाकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। सुपञ्चधा सरस्वती विराजते यदन्तरे तथैव योजनायतं विभाति तीर्थनायकम् अनेकदैवपैत्रतीर्थसागरं रसाकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। यमादिसंयुतो नरस्त्रिपुष्करं निमज्जति पितामहश्च माधवोऽप्युमाधवः प्रसन्नतां प्रयान्ति तत्पदं ददत्ययत्नतो गुणाकरं नमामि ब्रह्मपुष्करं सवैष्णवं शशाङ्करम्। इदं हि पुष्कराष्टकं सुनीतिनीरजश्रितं स्थितं मदीयमानसे कदापि मापगच्छतु त्रिसन्ध्यमापठन्ति ये त्रिपुष्कराष्टकं नराः प्रदीप्तदेहभूषणा भवन्त्युमेष किङ्कराः। इति श्रीमदादिशङ्कराचार्यविरचित पुष्कराष्टकम्।